अभिवादये अहमस्मि यशी भारद्वाजः तत्र भवतां भवतीनां च स्वागतं दूरदर्शन वार्ता प्रसारणे अस्मिन् अथ वार्ताः प्रधानमंत्री श्री नरेन्द्र मोदी अद्य बांग्लादेश यात्रार्थं प्रस्थास्यति प्रधानमन्त्रिणः एषा यात्रा भारत बांग्लादेशयोर्मध्ये सम्बन्धान् दृढयितुं ऐतिहासिकी यात्रा भविष्यति प्रस्तुयते अस्मिन् विषये एकं विवरणम् प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना स्वीय शपथक ग्रहण समारंभे प्रतिवेशी राष्ट्राध्यक्षान् समाहूय यस्य कूटनयस्य शिलान्यासः अनुष्ठितः आसीत् तमेव कूटनयम् अग्रे सारयन् प्रधानमन्त्री बांग्लादेशं व्रजति प्रधानमन्त्री स्वीयैः सकलैः निर्णयैः प्रतिवेशिभिः साकं भद्रतरं सम्बन्धम् आपादयितुं सततं चेष्टते तदीया बांग्लादेश यात्रा तस्यैव प्रयासस्य अंगत्वेन राजते प्रधानमन्त्रिणः यात्रावधौ द्वयोर देशयोर मध्ये एकः तादृशः सन्धिः हस्ताक्षरैः प्रमाणीकरिष्यते येन इतिहास परिवर्तनं सम्भाव्यते प्रधानमन्त्रिणः यात्रावधौ प्रमुखम् अवधानं देशद्वयस्य मध्ये सीमसन्धिपत्रे हस्ताक्षराय भविता येन हि भारत बांग्लादेशयोर मध्ये बहुभ्यो वर्षेभ्यः प्रवर्तमाना सीम समस्या समाहिता भविष्यति भारत बांग्लादेशयोर मध्ये ऐतिहासिक संधिना सीमांकनस्य कासांचन वसतीनां केषांचन भूमिक्षेत्राणां च आदान प्रदानयोर मार्गः निष्कंटको भविष्यति भारतेन बांग्लादेशाय आहत्य षष्ट्युत्तरैक शताधिक सप्तदश सहस्र एकर परिमित क्षेत्रस्य एकादशोत्तरैक शतमिताः प्रदेशाः अर्पयिष्यन्ते बांग्लादेशः भारताय आहत्य दशोत्तरैक शताधिक सप्तसहस्र एकर परिमित क्षेत्रस्य एकपञ्चाशत् प्रदेशान् समर्पयिष्यति वस्तुतः भारत बांग्लादेशयोः सीम्नः द्वयोर देशयोः तादृशाः सहस्रशः जनाः निवसन्ति ये कतरस्यापि राष्ट्रस्य नागरिका नैव आसन् एते जनाः सीम्नः उभयोरपि देशोः द्विषष्ट्युत्तरैकशतमितेषु लघुबृहदाकारकेषु भूखण्डेषु निवसन्तो वर्तन्ते वयं प्रधानमन्त्रिणः ढाकायात्रां सोत्कण्ठं प्रतीक्षामहे सन्धिरनन्तरं प्रायेण सार्धैकपञ्चाशत्सहस्रसङ्ख्याकानां स्वप्नः पूर्णतां यास्यति अन्ततो गत्वा वयं स्वतन्त्राः भविष्यामः प्रायेण एकोनसप्ततिवर्षाणां प्रतीक्षानन्तरं वयम् अन्ततो गत्वा स्वातन्त्र्यं लप्स्यामहे प्रायः द्विपञ्चाशत्सहस्रसङ्ख्याकाः जनाः स्वतन्त्राः भविष्यन्ति वयं तदैव सन्तुष्टाः भविष्यामः यदा प्रधानमन्त्री नरेन्द्र मोदी मुख्यमन्त्री ममता बेनर्जी च सन्धिम् अन्त्यरूपेण आपादयिष्यतः अयं सन्धिः कियन् माहात्म्यं विभर्ति इत्येतत् वृत्तेन अनेनैव अनुमातुं शक्यते यत् पश्चिमबङ्गालस्य मुख्यमन्त्री सुश्रीः ममता बेनर्जी अपि प्रधानमन्त्रिणा साकं बांग्लादेशस्य यात्रां विधास्यति संक्षेपेण वक्तुं शक्यते यत् प्रधानमन्त्रिणः इयं यात्रा न केवलं षट्पञ्चाशद्वर्षेभ्यः प्रवर्तमानं विवादं समापयिष्यति अपि तु सम्बन्धानाम् अभिनवम् अध्यायम् अपि समुद्घाटयिष्यति संस्कृतवार्ताः डीडी न्यूज बांग्लादेश यात्रावधौ प्रधानमन्त्री श्रीमोदी नैकेषु कार्यक्रमेषु उपस्थास्यति रविवासरे प्रधानमन्त्री बांग्लादेश प्रधानमन्त्रिणा शेख हसीना महोदयया अथ च पश्चिमबंगाल मुख्यमन्त्रिणा ममता बैनर्जी महाभागया साकं कोलकाता ढाका अगरतला बस सेवां ढाका शिलांग गुवाहाटी बस सेवां च समुद्घाटयिष्यति प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः नीदरलैण्ड देशस्य प्रधानमन्त्रिणः मार्क रट्ट महोदयस्य च मध्ये शुक्रवासरे द्विपक्षीयं सम्भाषणम् अनुष्ठितम् द्वयोर्मध्ये पारस्परिक सम्बन्धाः अनेके वैश्विकाः प्रादेशिकाश्च विषयाः विस्तरेण परिचर्चिताः सम्भाषणावधौ देशद्वयमध्ये अनेके सन्धयः हस्ताक्षरिताः
प्रावृत्कालिकायाः वृष्टेः आरम्भविषये सर्वमपि अनुमानजातम् इदानीम् अवसितम्। कामं चतुर्णां दिवसानां विलम्बेन, परञ्च अन्ततो गत्वा ह्यः दक्षिणपश्चिम प्रावृत्कालिकी वृष्टिः केरलराज्ये समारब्धा। फ्रेंच ओपन टेनिस क्रीडा श्रृंखलायां महिला युग्मस्य अंत्यस्पर्धा अद्य सेरेना विलियम्स लूसी साफारोवा चेत्यनयोर्मध्ये क्रीडिष्यति। सेरेना अस्याः स्पर्धायाः विजयश्रियं पूर्वमपि द्विवारं अधिगतवती। अपरतः चेक गणराज्यस्य साफारोवा प्रथमवारं अस्याः स्पर्धा मालिकायाः अंत्यचक्रं प्रविष्टा। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।